हनुमत् पंचर स्तोत्रम श्री पराशर संहितांतर्गते चतुस्सप्तितमः पटलः हनुमत् पंचर कथनं पराशरः पंचरत्न प्रविश्यामि शृणु मैत्रेय आदरात् अस्य पंचरस्य ऋषि श्रीरामचंद्र भगवानिति च छन्दोनुष्टुप् श्री पंचवक्त्र हनुमान् देवतेति च ह्यां बीजं स्वाहा शक्ति प्रणवो कीलकं स्मृतः मंत्रोक्त देवता प्रसाद सिद्ध्यर्थे विनियोगः दीर्घयाम् आययायुक्तैः षडङ्गैः परिकीर्तितः रामदूत वानरमुख वायुनन्दन तथा नरसिंहमुखपूर्वकम् अञ्जनासूनुः परञ्च गरुडमुख च तथा हरिमर्कटपदं परं क्रोडमुखं पदच्छान्तं रामकार्यादुरन्दरः ततो अश्वमुखच्छान्तं सर्वराक्षसनाशनः सर्वे मुखशब्दान्तः सर्वं चतुर्द्यं तं गताः षडङ्गे करङ्गादयो ह्यां षट्कादिभिः संयुतं न्यसेत् सर्वमनन्यदीः ततोद्यानं पठित्वा तु पूर्वोक्तमार्गतो वापि पञ्चरमारभेत्ततः आदौ प्रणवमुच्चार्य वन्दे हरिपदं ततः उच्चार्य मर्कटपदं मर्कटायेति चोच्चरेत् अग्रिजायां समुच्चाय द्वादशार्णौ महामनुः शिरः पातु मम साधु सर्वसौख्यप्रदायकः आदौ प्रणवमुच्चार्य कपिबीजं ततोच्चरेत् नृसिंहबीजमुच्चार्य गरुडश्च समुच्चरेत् वराहबीजमुच्चार्य हयग्रीवं ततोच्चरेन् नमः पदं ततोच्चार्य स पञ्चास्य महाकपेः चतुर्दशार्णमन्त्रोऽयं मुखं पायात् सदा ममम् आदौ प्रणवमुच्चार्य नमो भगवते पदं पञ्चवदनाय चोच्चार्य पूर्वमुखेति चोच्चरेत् वानरं बीजमुच्चार्य कपिमुखाय चोच्चरेत् सर्वशत्रुहरायेति महाबलाय चोच्चरेत् अग्रिजायां ततोच्चार्य सप्तत्रिशां षाक्षराभितः कंठं मम साधु पातु सर्वशत्रुविनाशकः उच्चार्यं प्रणवं चादु नमो भगवतेति च नारसिंहं महाबीज कराल पदमुच्चरेत् नृसिंहाय पदं चोक्त्या सकलभूतप्रेत च पिशाच ब्रह्मराक्षस प्रमथनाय पदं वदेत् अग्रिजायां ततोच्चार्य वसुदेवेदार्णको मनुः हृदयं मे सदा पातु सर्वशत्रुविनाशकः ओं नमो भगवतेति पञ्चवदनाय ततः पंचममुखेति चोर्चाय गारुडं बीजमुच्चरेत् वीरगरुडाय महाबलायेति पदं ततः सर्वनाग प्रमदना यान्ते सकलविषेति हराय स्वाहा त्वं ततः वेदाभ्यक्षर संयुतः हनुमन्मोदरं पातु सर्वरोगनिबर्हणः ओं नमो भगवतेति पञ्चवदनाय ततः उत्तरमुखे चोर्च्वायं क्रोडवाग्बीजमुच्चरेत् आदिवाराः सर्वसम्पत्प्रदाय निधिभूमि च प्रदाय पश्चाज्वरेति रोगनिकृन्तन स्वाहा नावीं पातु मम सदा सुखसौभाग्यहेतुकः नेत्र बाणार्णको मनोः पश्चात् प्रणवमुच्चरेत् ओं नमो भगवते पञ्चवदनाय पदं ततः ऊर्ध्वमुखेत्यन्ते हयबीजं ततः परं हयग्रीवाय सकलप्रदाय सकलेति च जनवशीकरणाय सकलदानवान्तकाय पञ्चात् प्रज्ञाय स्वाहेति षट् सदर्नको मनुः मम जानुद्वयं पातु सर्वराक्षसनाशकः ओं च ह्रीं मित्ययं चोक्त्वा नमो भगवते ततः ब्रह्मास्त्रसंहारकाय राक्षसकुलनाशयेति पताक हनुमतेति मायाबीजत्रयं ततः क्रोडास्त्रवह्निजायां तं मनुः पादद्वयं मम ओं नमः पञ्चवक्त्राय नाभिदेशं सदा मम ह्रीं नमः पञ्चवक्त्राय पातु जङ्घद्वयं मम ह्रूं नमः पञ्चवक्त्राय पातु जानुद्वयं मम हैं नमः पञ्चवक्त्राय पादद्वन्द्वं सदावतु हौं नमः पञ्चवक्त्राय काटिदेशं सदावतु रः नमः पञ्चवक्त्राय चोदरं पातु सर्वदा ए नमः पञ्चवक्त्राय हृदयं पातु सर्वदा क्लां नमः पञ्चवक्त्राय बाहुयुग्मं सदावतु क्लीं नमः पञ्चवक्त्राय करयुग्मं सदावतु क्लुं नमः पञ्चवक्त्राय कण्ठदेशं सदावतु क्लैं नमः पञ्चवक्त्राय चुबुकं मे सदावतु क्लौं नमः पञ्चवक्त्राय पातु चोष्ठद्वयं मम क्लः नमः पञ्चवक्त्राय नेत्रयुग्मं सदावतु रां नमः पञ्चवक्त्राय श्रोत्रयुग्मं सदावतु ह्रीं नमः पञ्चवक्त्राय फालं पातु महाबलः रूं नमः पञ्चवक्त्राय शिरः पायात् सदा मम
रैं नमः पंचवक्त्राय शिखा मम सदावतु। रौं नमः पंचवक्त्राय मूर्धानं पातु सर्वदा। रः नमः पंचवक्त्राय मुखं पातु सदा मम। श्रां नमः पंचवक्त्राय श्रोत्रयुग्मं सदावतु। श्रीं नमः पंचवक्त्राय नेत्रयुग्मं सदा मम। शूं नमः पंचवक्त्राय पातु चोष्टद्वयं मम। श्रैः नमः पंचवक्त्राय भूयुग्मं पातु सर्वदा। श्रौं नमः पंचवक्त्राय नासिकां पातु सर्वदा। चः नमः पंचवक्त्राय कण्ठं पातु कपीश्वरः। ग्लां नमः पंचवक्त्राय पातु वक्षस्थलं मम। ग्लीं नमः पंचवक्त्राय बाहुयुग्मं सदा मम। ग्लूं नमः पंचवक्त्राय करयुग्मं सदावतु। ग्लैः नमः पंचवक्त्राय मम पातु बलित्रय। ग्लौं नमः पंचवक्त्राय चोरदं पातु सर्वदा। ग्लः नमः पंचवक्त्राय नाभिं पातु सदा मम। आं नमः पंचवक्त्राय वानराय कटिं मम। ईं नमः पंचवक्त्राय ऊर्युग्मं सदावतु। ऊं नमः पंचवक्त्राय जानुद्वन्द्वं सदा मम। ऐं नमः पंचवक्त्राय गुल्फद्वन्द्वं सदावतु। ॐ नमः पंचवक्त्राय पादद्वन्द्वं सदावतु। अह नमः पंचवक्त्राय सर्वाङ्गानि सदावतु। वानरः पूर्वतः पातु दक्षिणे नरकेसरिः। प्रतीच्यां पातु गरुड उत्तरे पातु सूकरः ऊर्ध्वं हयाननः पातु सर्वतः पातु मृत्युः। वानरः पूर्वतः पातु आग्नेयं वायुनन्दनः। दक्षिणे पातु हनुमान् निरुते केसरी प्रियः। प्रतीच्यां पातु दैत्यार्हि वायव्यां पातु मङ्गलः। उत्तरे रामदासस्तु निम्रं युद्ध-विशारदः। ऊर्ध्वे रामसखः पातु पाताले च कपीश्वरः। सर्वतः पातु पञ्चास्यः सर्वरोगविकृन्तनः। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः। पातु प्रतीचि मक्षग्नो उदीच्यां सागरतारकः। ऊर्ध्वं केसरी नन्दनः पात्वदा दस्तादिष्णुभक्तः। पातु मध्यप्रदेशे तु सर्वलङ्काविदाहकः। एवं सर्वतो मां पातु पंचवक्त्रः सदा कपिः। सुग्रीवसचिवः पातु मस्तकं मम सर्वदा। वायुनन्दनः फालं मे महावीरः भूमध्यमं। नेत्रे छायापहारी च पातु श्रोत्रे प्लवङ्गमः। कपोलौ कर्णमूले च पातु श्रीरामकिङ्करः। नासाग्रमञ्जनासूनुः पातु वक्त्रः हरीश्वरः। पातु कण्ठ च दैत्यार्हि स्कन्दो पातु सुरार्चितः। जानो पातु महातेजः कर्पूरो चरणायुधः। नकायुधः पातु कक्षं पातु कपीश्वरः। सीताशोकापहारी तु स्तनो पातु निरन्तरं। लक्ष्मणः प्राणदातासौ कृच्छि पात्वनिशं मम। वक्षो मुद्रापहारी च पातु भुजायुधः। लकिनी भञ्जनः पातु पुष्टदेशो निरन्तरां। नामे च रामदासस्तु कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञः सन्दो पातु शिवप्रियः। ऊरु च जानुने पातु लङ्का प्रसादभञ्जनः। जङ्गो पातु कपिश्रेष्ठ गुल्को पातु महाबलः। अचलो द्वारका पातु पादो भास्कर सन्निभः। अङ्गन्यामित सत्वाढ्यः पातु पादाङ्गुलिः सदा। सर्वाङ्गानि महाशूरः पातु मां रोमवान् सदा। भार्यां पातु महातेजः पुत्रान् पातु नकायुधः। पशून् पञ्चाननः पातु क्षेत्रं पातु कपीश्वरः। बन्धून् पातु रघुश्रेष्ठः दासवः पवनसम्भवः। सीताशोकापहरी च गृहान् मम सदावतु। हनुमत्पञ्जरं यस्तु पठेद्विदान् विचक्षणः। स एष पुरुषश्रेष्ठो भक्तिमुक्तिश्च विन्दति। कालत्रयेऽप्येककाले पठेन्मासत्रयं नरः। सर्वशत्रून् क्षणे जित्वा स्वयं च विजयी भवेत्। अर्धरात्रौ जले स्थित्वा सप्तवारं पठेद्यति। क्षयापस्मारकृशादि तापज्वरनिवारणम्। अर्कवारेष्वत्थमूले स्थित्वा पठति यः पुमान् स पुमान् श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्। अनेन मन्त्रितं चापि यः पिबेत् रोगपीडितः स नरो रोगनिर्मुक्तः सुखी भवति निश्चयः। यो नित्यं ध्यायेद्यस्तु सर्वमन्त्रविनिर्मितं तं दृष्ट्वा देवता सर्वे नमस्यन्ति कपीश्वरं। राक्षसास्तु पलायन्ते भूता धावयन्ति सर्वतः। इदं पञ्चरमं ज्ञात्वा यो जपन् मन्त्रनायकं न शीघ्रं फलमाप्नोति सत्यं सत्यं मयोदितं। त्रिकालमेककालं वा पञ्चरं धारयेच्छुभं। पञ्चरं विधिवज्जत्वा स्तोत्रैः वेदान्तसंहितैः तोषयेदञ्जनासूनुं सर्वराक्षसमर्दनम्। इतीदं पञ्चरं यस्तु पञ्चवक्त्र हनुमतः धारयेत् श्रावयेद्वापि कृतकृत्यो भवेन्नरः। इति श्रीपराशरसंहितायां श्रीपराशरमैत्रेयसंवादे श्रीपञ्चमुख हनुमत्पञ्चरं नाम चतुस्सप्ततितमः पटलः।